युद्धे प्रियातिसंसर्वशः एवमुक्तं ऋषिकेशं गुडाकेशेन भारत शैल्यावृद्धर्मध्ये अस्थाविद्वारथोत्तमम् भीष्मद्रोणामुग्रः सर्वेषां च वैच्छितां वाचाधर्मैतां संवेदानुकुरोनिति यथा पश्यति शिवान् पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् ससुरान् शैलयोर्भयोरपि तान् समिच्छा कौन्तेय सर्वान् बन्धून् उपस्थितान् कृपया पर्यावेष्टं निशितं विद्वं ब्रवीत् अजोवाच दुष्टेवा सजनं कृष्णं योत्सवं समवस्तां जघुषोदाखानि च त्वमेव स्थिता युधे च प्राणान्त्यं प्रार्थनानि च आचार्या पित्रा पुत्रा तथा पितामहा मातुला ससुरा पुत्राः श्याला संभावानि ओम ब्राह्मणाय नमः ओम